श्री सिद्धिविनायकाय नमः। अथ श्री गणपति अष्टोत्तर शतनाम स्तोत्र। श्री शिव उवाच काश्यां तु बहवो विघ्नाः काशीवासवियोजकाः तच्छान्त्यर्थं ढुण्डिराजः पूजनीयः प्रयत्नतः अष्टोत्तरशतं दिव्यैर्गणेशस्यैव नामभिः कर्तव्यमतियत्नेन नवदुर्वाङ्कुरार्पणं हिरण्मयतनुं शुद्धं सर्वार्तिहरमव्ययं वरदं गणपं ध्यात्वा पूजाकार्या प्रयत्नतः ऋषिर्विघ्नेश इत्यादि नाम्नां सर्वेश्वरः शिवः देवता विघ्नराजोऽत्र छन्दोनुष्टुप् शुभप्रदं सर्वप्रत्यूहशमनं फलं शक्तिः सुधात्मिका कीलकं गणनाथस्य पूजाकार्येति कामदा। ॐ विघ्नेशो विश्ववरदो विश्वचक्षुर्जगत्पतिः हिरण्यरूपः सर्वात्मा ज्ञानरूपो जगन्मयः सर्वज्ञः सर्वगः शान्तो गजास्यो विगतज्वरः विश्वमूर्तिरमेयात्मा विश्वाधारः सनातनः सामगानप्रियो मन्त्री सत्त्वाधारः सुराधिपः समस्तसाक्षी निर्द्वन्द्वो निर्लिप्तो मोघविक्रमः नियतो निर्मलः पुण्य कामदः कान्तिदः कविः कामरूपी कामवेशो कमलाक्षः कलाधरः सुमुखः सर्वदः शुद्धो मूषिकाधिपवाहनः दीर्घतुण्डघनुः श्रीमान् अनन्तो मोहवर्जितः वक्रतुण्डः शूर्पकर्णो परमं पावनेश्वरः योगीशो योगवन्द्याङ्घ्रि रुमाजनुर्यापहः एकदन्तो महाग्रीवः शरण्यः सिद्धसेवितः सिद्धिदः करुणासिन्धुः भगवान् भव्यविग्रहः विकटः कपिलो ढुण्डी रुग्रो भीमोदरः शुभः गणाध्यक्षो गणाराध्यो गणेशो गणनायकः ज्योतिः स्वरूपो भूतात्मा धूमकेतुरनाकुलः कुमारगुरुरानन्दो हेरम्बो वेदसंस्तुतः नागोपवीति दुर्धर्षो बालदूर्वाङ्कुरप्रियः भालचन्द्रो विश्वधामा शिवपुत्रो विनायकः लीलावलम्बितवपुः पूर्णः परमसुन्दरः विघ्नान्धकारमार्तण्डो विघ्नारण्यदवानलः सिन्धूरवदनो नित्यो प्रभुः प्रथमपूजितः शरण्यदिव्यपादाब्जो भक्तमन्दारभूरुहः रत्नसिंहासनासीनो मणिकुण्डलमण्डितः भक्तकल्याणदोमेयः कल्याणगुणसंश्रयः एतानि दिव्यनामानि गणेशस्य महात्मनः पठनीयानि यत्नेन सर्वथा सर्वदेहिभिः नाम्नामेकैकमेतेषां सर्वसिद्धिप्रदायकं सर्वविघ्नेशनाम्नां तु फलं वक्तुं न शक्यते एकैकमेव तन्नाम दिव्यं जप्त्वा मुनीश्वराः प्रत्यूहमात्ररहितास्तिष्ठन्ति शिवपूजकाः दूर्वायुग्मानि सङ्गृह्य नूतनान्यतियत्नतः पूजनीयो गणाध्यक्षो नाम्नामेकैकसङ्ख्यया नभस्य शुक्लपक्षस्य चतुर्थ्यां विधिपूर्वकं वक्रतुण्डे शकुण्डे तु स्नानं कृत्वा प्रयत्नतः वक्रतुण्डे समाराध्य सर्वाभीष्टप्रदायकं ध्यायेद् अघहरं शुद्ध काञ्चनाभमनामयं ततः पूजां यथाशास्त्रं कृत्वा दूर्वाङ्कुरैर्नवः पूजाकार्या विशेषेण नामोच्चारणपूर्वकं
ततश्च मोदकै दिव्यैः सुगन्धिघृतपाचितैः नैवेद्यं कल्पयेद्दिव्यं गणेशाय शुभावहम् अन्यैश्च परमानाद्यैर्भक्ष्यैर्भोज्यैर्मनोहरैः तोषणीयः प्रयत्नेन वक्रतुण्डविनायकः प्रदक्षिणनमस्कारैर्दिव्यैस्तन्नामसङ्ख्यया कर्तव्या नियतं शुद्धैर्मौनव्रतपरायणः ततः सन्तर्प्य विधिच्छैवान् ब्राह्मणान् सम्भवान् पुनरभ्यर्च्य विघ्नेशम् इमं मन्त्रमुदीरयेत् वक्रतुण्डसुराराध्य सूर्यकोटिसमप्रभ निर्विघ्नेनैव सततं काशीवासं प्रयच्छ मे इति सम्प्रार्थ्य विधिवत् पूजां कृत्वा पुनर्मुदा नमस्कृत्वा प्रसाद्यैनं गच्छेद्धुण्डिविनायकं ढुण्डिराजार्चनं सम्यक् कर्तव्यं विधिपूर्वकं तत्रैवार्चाविशेषेण पूजां कृत्वा ततः परं श्रीगणपति देवार्पणमस्तु। ॐ विघ्नेशो विश्ववरदो विश्वचक्षुर्जगत्पतिः हिरण्यरूपः सर्वात्मा ज्ञानरूपो जगन्मयः सर्वज्ञः सर्वगः शान्तो गजास्यो विगतज्वरः विश्वमूर्तिरमेयात्मा विश्वाधारः सनातनः सामगानप्रियो मन्त्री सत्त्वाधारः सुराधिपः समस्तसाक्षी निर्द्वन्द्वो निर्लिप्तो मोघविक्रमः नियतो निर्मलः पुण्य कामदः कान्तिदः कविः कामरूपी कामवेशो कमलाक्षः कलाधरः सुमुखः सर्वदः शुद्धो मूषिकाधिपवाहनः दीर्घतुण्डघनुः श्रीमान् अनन्तो मोहवर्जितः वक्रतुण्डः शूर्पकर्णो परमं पावनेश्वरः योगीशो योगवन्द्याङ्घ्रि रुमाजनुर्यापहः एकदन्तो महाग्रीवः शरण्यः सिद्धसेवितः सिद्धिदः करुणासिन्धुः भगवान् भव्यविग्रहः विकटः कपिलो ढुण्डी रुग्रो भीमोदरः शुभः गणाध्यक्षो गणाराध्यो गणेशो गणनायकः ज्योतिः स्वरूपो भूतात्मा धूमकेतुरनाकुलः कुमारगुरुरानन्दो हेरम्बो वेदसंस्तुतः नागोपवीति दुर्धर्षो बालदूर्वाङ्कुरप्रियः भालचन्द्रो विश्वधामा शिवपुत्रो विनायकः लीलावलम्बितवपुः पूर्णः परमसुन्दरः विघ्नान्धकारमार्तण्डो विघ्नारण्यदवानलः सिन्धूरवदनो नित्यो प्रभुः प्रथमपूजितः शरण्यदिव्यपादाब्जो भक्तमन्दारभूरुहः रत्नसिंहासनासीनो मणिकुण्डलमण्डितः भक्तकल्याणदोमेयः कल्याणगुणसंश्रयः एतानि दिव्यनामानि गणेशस्य महात्मनः पठनीयानि यत्नेन सर्वथा सर्वदेहिभिः नाम्नामेकैकमेतेषां सर्वसिद्धिप्रदायकं सर्वविघ्नेशनाम्नां तु फलं वक्तुं न शक्यते एकैकमेव तन्नाम दिव्यं जप्त्वा मुनीश्वराः प्रत्यूहमात्ररहितास्तिष्ठन्ति शिवपूजकाः दूर्वायुग्मानि सङ्गृह्य नूतनान्यतियत्नतः पूजनीयो गणाध्यक्षो नाम्नामेकैकसङ्ख्यया नभस्य शुक्लपक्षस्य चतुर्थ्यां विधिपूर्वकं वक्रतुण्डे शकुण्डे तु स्नानं कृत्वा प्रयत्नतः वक्रतुण्डे समाराध्य सर्वाभीष्टप्रदायकं ध्यायेद् अघहरं शुद्ध काञ्चनाभमनामयं ततः पूजां यथाशास्त्रं कृत्वा दूर्वाङ्कुरैर्नवः
पूजाकार्याविशेषेण नामोच्चारणपूर्वकं ततश्च मोदकै दिव्यैः सुगन्धिघृतपाचितैः नैवेद्यं कल्पयेद्दिव्यं गणेशाय शुभावहम् अन्यैश्च परमानाद्यैर्भक्ष्यैर्भोज्यैर्मनोहरैः तोषणीयः प्रयत्नेन वक्रतुण्डविनायकः प्रदक्षिणनमस्कारैर्दिव्यैस्तन्नामसङ्ख्यया कर्तव्या नियतं शुद्धैर्मौनव्रतपरायणः ततः सन्तर्प्य विधिच्छैवान् ब्राह्मणान् सम्भवान् पुनरभ्यर्च्य विघ्नेशम् इमं मन्त्रमुदीरयेत् वक्रतुण्डसुराराध्य सूर्यकोटिसमप्रभ निर्विघ्नेनैव सततं काशीवासं प्रयच्छ मे इति सम्प्रार्थ्य विधिवत् पूजां कृत्वा पुनर्मुदा नमस्कृत्वा प्रसाद्यैनं गच्छेद्धुण्डिविनायकं ढुण्डिराजार्चनं सम्यक् कर्तव्यं विधिपूर्वकं तत्रैवार्चाविशेषेण पूजां कृत्वा ततः परं श्रीगणपति देवार्पणमस्तु। ॐ विघ्नेशो विश्ववरदो विश्वचक्षुर्जगत्पतिः हिरण्यरूपः सर्वात्मा ज्ञानरूपो जगन्मयः सर्वज्ञः सर्वगः शान्तो गजास्यो विगतज्वरः विश्वमूर्तिरमेयात्मा विश्वाधारः सनातनः सामगानप्रियो मन्त्री सत्त्वाधारः सुराधिपः समस्तसाक्षी निर्द्वन्द्वो निर्लिप्तो मोघविक्रमः नियतो निर्मलः पुण्य कामदः कान्तिदः कविः कामरूपी कामवेशो कमलाक्षः कलाधरः सुमुखः सर्वदः शुद्धो मूषिकाधिपवाहनः दीर्घतुण्डघनुः श्रीमान् अनन्तो मोहवर्जितः वक्रतुण्डः शूर्पकर्णो परमं पावनेश्वरः योगीशो योगवन्द्याङ्घ्रि रुमाजनुर्यापहः एकदन्तो महाग्रीवः शरण्यः सिद्धसेवितः सिद्धिदः करुणासिन्धुः भगवान् भव्यविग्रहः विकटः कपिलो ढुण्डी रुग्रो भीमोदरः शुभः गणाध्यक्षो गणाराध्यो गणेशो गणनायकः ज्योतिः स्वरूपो भूतात्मा धूमकेतुरनाकुलः कुमारगुरुरानन्दो हेरम्बो वेदसंस्तुतः नागोपवीति दुर्धर्षो बालदूर्वाङ्कुरप्रियः भालचन्द्रो विश्वधामा शिवपुत्रो विनायकः लीलावलम्बितवपुः पूर्णः परमसुन्दरः विघ्नान्धकारमार्तण्डो विघ्नारण्यदवानलः सिन्धूरवदनो नित्यो प्रभुः प्रथमपूजितः शरण्यदिव्यपादाब्जो भक्तमन्दारभूरुहः रत्नसिंहासनासीनो मणिकुण्डलमण्डितः भक्तकल्याणदोमेयः कल्याणगुणसंश्रयः एतानि दिव्यनामानि गणेशस्य महात्मनः पठनीयानि यत्नेन सर्वथा सर्वदेहिभिः नाम्नामेकैकमेतेषां सर्वसिद्धिप्रदायकं सर्वविघ्नेशनाम्नां तु फलं वक्तुं न शक्यते एकैकमेव तन्नाम दिव्यं जप्त्वा मुनीश्वराः प्रत्यूहमात्ररहितास्तिष्ठन्ति शिवपूजकाः दूर्वायुग्मानि सङ्गृह्य नूतनान्यति यत्नतः पूजनीयो गणाध्यक्षो नाम्नामेकैकसङ्ख्यया नभस्य शुक्लपक्षस्य चतुर्थ्यां विधिपूर्वकं वक्रतुण्डे शकुण्डे तु स्नानं कृत्वा प्रयत्नतः वक्रतुण्डे समाराध्य सर्वाभीष्टप्रदायकं ध्यायेद् अघहरं शुद्ध काञ्चनाभमनामयं
ततः पूजां यथाशास्त्रं कृत्वा दूर्वाङ्कुरैर्नवः पूजाकार्याविशेषेण नामोच्चारणपूर्वकं ततश्च मोदकै दिव्यैः सुगन्धिघृतपाचितैः नैवेद्यं कल्पयेद्दिव्यं गणेशाय शुभावहम् अन्यैश्च परमानाद्यैर्भक्ष्यैर्भोज्यैर्मनोहरैः तोषणीयः प्रयत्नेन वक्रतुण्डविनायकः प्रदक्षिणनमस्कारैर्दिव्यैस्तन्नामसङ्ख्यया कर्तव्या नियतं शुद्धैर्मौनव्रतपरायणः ततः सन्तर्प्य विधिच्छैवान् ब्राह्मणान् सम्भवान् पुनरभ्यर्च्य विघ्नेशम् इमं मन्त्रमुदीरयेत् वक्रतुण्डसुराराध्य सूर्यकोटिसमप्रभ निर्विघ्नेनैव सततं काशीवासं प्रयच्छ मे इति सम्प्रार्थ्य विधिवत् पूजां कृत्वा पुनर्मुदा नमस्कृत्वा प्रसाद्यैनं गच्छेद्धुण्डिविनायकं ढुण्डिराजार्चनं सम्यक् कर्तव्यं विधिपूर्वकं तत्रैवार्चाविशेषेण पूजां कृत्वा ततः परं श्रीगणपति देवार्पणमस्तु। ॐ विघ्नेशो विश्ववरदो विश्वचक्षुर्जगत्पतिः हिरण्यरूपः सर्वात्मा ज्ञानरूपो जगन्मयः सर्वज्ञः सर्वगः शान्तो गजास्यो विगतज्वरः विश्वमूर्तिरमेयात्मा विश्वाधारः सनातनः सामगानप्रियो मन्त्री सत्त्वाधारः सुराधिपः समस्तसाक्षी निर्द्वन्द्वो निर्लिप्तो मोघविक्रमः नियतो निर्मलः पुण्य कामदः कान्तिदः कविः कामरूपी कामवेशो कमलाक्षः कलाधरः सुमुखः सर्वदः शुद्धो मूषिकाधिपवाहनः दीर्घतुण्डघनुः श्रीमान् अनन्तो मोहवर्जितः वक्रतुण्डः शूर्पकर्णो परमं पावनेश्वरः योगीशो योगवन्द्याङ्घ्रि रुमाजनुर्यापहः एकदन्तो महाग्रीवः शरण्यः सिद्धसेवितः सिद्धिदः करुणासिन्धुः भगवान् भव्यविग्रहः विकटः कपिलो ढुण्डी रुग्रो भीमोदरः शुभः गणाध्यक्षो गणाराध्यो गणेशो गणनायकः ज्योतिः स्वरूपो भूतात्मा धूमकेतुरनाकुलः कुमारगुरुरानन्दो हेरम्बो वेदसंस्तुतः नागोपवीति दुर्धर्षो बालदूर्वाङ्कुरप्रियः भालचन्द्रो विश्वधामा शिवपुत्रो विनायकः लीलावलम्बितवपुः पूर्णः परमसुन्दरः विघ्नान्धकारमार्तण्डो विघ्नारण्यदवानलः सिन्धूरवदनो नित्यो प्रभुः प्रथमपूजितः शरण्यदिव्यपादाब्जो भक्तमन्दारभूरुहः रत्नसिंहासनासीनो मणिकुण्डलमण्डितः भक्तकल्याणदोमेयः कल्याणगुणसंश्रयः एतानि दिव्यनामानि गणेशस्य महात्मनः पठनीयानि यत्नेन सर्वथा सर्वदेहिभिः नाम्नामेकैकमेतेषां सर्वसिद्धिप्रदायकं सर्वविघ्नेशनाम्नां तु फलं वक्तुं न शक्यते एकैकमेव तन्नाम दिव्यं जप्त्वा मुनीश्वराः प्रत्यूहमात्ररहितास्तिष्ठन्ति शिवपूजकाः दूर्वायुग्मानि सङ्गृह्य नूतनान्यतियत्नतः पूजनीयो गणाध्यक्षो नाम्नामेकैकसङ्ख्यया नभस्य शुक्लपक्षस्य चतुर्थ्यां विधिपूर्वकं वक्रतुण्डे शकुण्डे तु स्नानं कृत्वा प्रयत्नतः
वक्रतुण्डे समाराध्य सर्वाभीष्टप्रदायकं ध्यायेद् अघहरं शुद्ध काञ्चनाभमनामयम् ततः पूजां यथाशास्त्रं कृत्वा दूर्वाङ्कुरैर्नवः पूजाकार्याविशेषेण नामोच्चारणपूर्वकं ततश्च मोदकै दिव्यैः सुगन्धिघृतपाचितैः नैवेद्यं कल्पयेद्दिव्यं गणेशाय शुभावहम् अन्यैश्च परमानाद्यैर्भक्ष्यैर्भोज्यैर्मनोहरैः तोषणीयः प्रयत्नेन वक्रतुण्डविनायकः प्रदक्षिणनमस्कारैर्दिव्यैस्तन्नामसङ्ख्यया कर्तव्या नियतं शुद्धैर्मौनव्रतपरायणः ततः सन्तर्प्य विधिच्छैवान् ब्राह्मणान् सम्भवान् पुनरभ्यर्च्य विघ्नेशम् इमं मन्त्रमुदीरयेत् वक्रतुण्डसुराराध्य सूर्यकोटिसमप्रभ निर्विघ्नेनैव सततं काशीवासं प्रयच्छ मे इति सम्प्रार्थ्य विधिवत् पूजां कृत्वा पुनर्मुदा नमस्कृत्वा प्रसाद्यैनं गच्छेद्धुण्डिविनायकं ढुण्डिराजार्चनं सम्यक् कर्तव्यं विधिपूर्वकं तत्रैवार्चाविशेषेण पूजां कृत्वा ततः परं श्रीगणपति देवार्पणमस्तु। ॐ विघ्नेशो विश्ववरदो विश्वचक्षुर्जगत्पतिः हिरण्यरूपः सर्वात्मा ज्ञानरूपो जगन्मयः सर्वज्ञः सर्वगः शान्तो गजास्यो विगतज्वरः विश्वमूर्तिरमेयात्मा विश्वाधारः सनातनः सामगानप्रियो मन्त्री सत्त्वाधारः सुराधिपः समस्तसाक्षी निर्द्वन्द्वो निर्लिप्तो मोघविक्रमः नियतो निर्मलः पुण्य कामदः कान्तिदः कविः कामरूपी कामवेशो कमलाक्षः कलाधरः सुमुखः सर्वदः शुद्धो मूषिकाधिपवाहनः दीर्घतुण्डघनुः श्रीमान् अनन्तो मोहवर्जितः वक्रतुण्डः शूर्पकर्णो परमं पावनेश्वरः योगीशो योगवन्द्याङ्घ्रि रुमाजनुर्यापहः एकदन्तो महाग्रीवः शरण्यः सिद्धसेवितः सिद्धिदः करुणासिन्धुः भगवान् भव्यविग्रहः विकटः कपिलो ढुण्डी रुग्रो भीमोदरः शुभः गणाध्यक्षो गणाराध्यो गणेशो गणनायकः ज्योतिः स्वरूपो भूतात्मा धूमकेतुरनाकुलः कुमारगुरुरानन्दो हेरम्बो वेदसंस्तुतः नागोपवीति दुर्धर्षो बालदूर्वाङ्कुरप्रियः भालचन्द्रो विश्वधामा शिवपुत्रो विनायकः लीलावलम्बितवपुः पूर्णः परमसुन्दरः विघ्नान्धकारमार्तण्डो विघ्नारण्यदवानलः सिन्धूरवदनो नित्यो प्रभुः प्रथमपूजितः शरण्यदिव्यपादाब्जो भक्तमन्दारभूरुहः रत्नसिंहासनासीनो मणिकुण्डलमण्डितः भक्तकल्याणदोमेयः कल्याणगुणसंश्रयः एतानि दिव्यनामानि गणेशस्य महात्मनः पठनीयानि यत्नेन सर्वथा सर्वदेहिभिः नाम्नामेकैकमेतेषां सर्वसिद्धिप्रदायकं सर्वविघ्नेशनाम्नां तु फलं वक्तुं न शक्यते एकैकमेव तन्नाम दिव्यं जप्त्वा मुनीश्वराः प्रत्यूहमात्ररहितास्तिष्ठन्ति शिवपूजकाः दूर्वायुग्मानि सङ्गृह्य नूतनान्यतियत्नतः पूजनीयो गणाध्यक्षो नाम्नामेकैकसङ्ख्यया नभस्य शुक्लपक्षस्य चतुर्थ्यां विधिपूर्वकं
वक्रतुण्डे शकुण्डे तु स्नानं कृत्वा प्रयत्नतः वक्रतुण्डे समाराध्य सर्वाभीष्टप्रदायकं ध्यायेद् अघहरं शुद्ध काञ्चनाभमनामयम् ततः पूजां यथाशास्त्रं कृत्वा दूर्वाङ्कुरैर्नवः पूजाकार्याविशेषेण नामोच्चारणपूर्वकं ततश्च मोदकैः दिव्यैः सुगन्धिघृतपाचितैः नैवेद्यं कल्पयेद्दिव्यं गणेशाय शुभावहम् अन्यैश्च परमानाद्यैर्भक्ष्यैर्भोज्यैर्मनोहरैः तोषणीयः प्रयत्नेन वक्रतुण्डविनायकः प्रदक्षिणनमस्कारैर्दिव्यैस्तन्नामसङ्ख्यया कर्तव्या नियतं शुद्धैर्मौनव्रतपरायणः ततः सन्तर्प्य विधिच्छैवान् ब्राह्मणान् सम्भवान् पुनरभ्यर्च्य विघ्नेशम् इमं मन्त्रमुदीरयेत् वक्रतुण्डसुराराध्य सूर्यकोटिसमप्रभ निर्विघ्नेनैव सततं काशीवासं प्रयच्छ मे इति सम्प्रार्थ्य विधिवत् पूजां कृत्वा पुनर्मुदा नमस्कृत्वा प्रसाद्यैनं गच्छेद्धुण्डिविनायकं ढुण्डिराजार्चनं सम्यक् कर्तव्यं विधिपूर्वकं तत्रैवार्चाविशेषेण पूजां कृत्वा ततः परं श्रीगणपति देवार्पणमस्तु। ॐ विघ्नेशो विश्ववरदो विश्वचक्षुर्जगत्पतिः हिरण्यरूपः सर्वात्मा ज्ञानरूपो जगन्मयः सर्वज्ञः सर्वगः शान्तो गजास्यो विगतज्वरः विश्वमूर्तिरमेयात्मा विश्वाधारः सनातनः सामगानप्रियो मन्त्री सत्त्वाधारः सुराधिपः समस्तसाक्षी निर्द्वन्द्वो निर्लिप्तो मोघविक्रमः नियतो निर्मलः पुण्य कामदः कान्तिदः कविः कामरूपी कामवेशो कमलाक्षः कलाधरः सुमुखः सर्वदः शुद्धो मूषिकाधिपवाहनः दीर्घतुण्डघनुः श्रीमान् अनन्तो मोहवर्जितः वक्रतुण्डः शूर्पकर्णो परमं पावनेश्वरः योगीशो योगवन्द्याङ्घ्रि रुमाजनुर्यापहः एकदन्तो महाग्रीवः शरण्यः सिद्धसेवितः सिद्धिदः करुणासिन्धुः भगवान् भव्यविग्रहः विकटः कपिलो ढुण्डी रुग्रो भीमोदरः शुभः गणाध्यक्षो गणाराध्यो गणेशो गणनायकः ज्योतिः स्वरूपो भूतात्मा धूमकेतुरनाकुलः कुमारगुरुरानन्दो हेरम्बो वेदसंस्तुतः नागोपवीति दुर्धर्षो बालदूर्वाङ्कुरप्रियः भालचन्द्रो विश्वधामा शिवपुत्रो विनायकः लीलावलम्बितवपुः पूर्णः परमसुन्दरः विघ्नान्धकारमार्तण्डो विघ्नारण्यदवानलः सिन्धूरवदनो नित्यो प्रभुः प्रथमपूजितः शरण्यदिव्यपादाब्जो भक्तमन्दारभूरुहः रत्नसिंहासनासीनो मणिकुण्डलमण्डितः भक्तकल्याणदोमेयः कल्याणगुणसंश्रयः एतानि दिव्यनामानि गणेशस्य महात्मनः पठनीयानि यत्नेन सर्वथा सर्वदेहिभिः नाम्नामेकैकमेतेषां सर्वसिद्धिप्रदायकं सर्वविघ्नेशनाम्नां तु फलं वक्तुं न शक्यते एकैकमेव तन्नाम दिव्यं जप्त्वा मुनीश्वराः प्रत्यूहमात्ररहितास्तिष्ठन्ति शिवपूजकाः दूर्वायुग्मानि सङ्गृह्य नूतनान्यति यत्नतः
पूजनीयो गणाध्यक्षो नाम्नामेकैकसङ्ख्यया नभस्य शुक्लपक्षस्य चतुर्थ्यां विधिपूर्वकं वक्रतुण्डे शकुण्डे तु स्नानं कृत्वा प्रयत्नतः वक्रतुण्डे समाराध्य सर्वाभीष्टप्रदायकं ध्यायेद् अघहरं शुद्ध काञ्चनाभमनामयम् ततः पूजां यथाशास्त्रं कृत्वा दूर्वाङ्कुरैर्नवः पूजाकार्याविशेषेण नामोच्चारणपूर्वकं ततश्च मोदकै दिव्यैः सुगन्धिघृतपाचितैः नैवेद्यं कल्पयेद्दिव्यं गणेशाय शुभावहम् अन्यैश्च परमानाद्यैर्भक्ष्यैर्भोज्यैर्मनोहरैः तोषणीयः प्रयत्नेन वक्रतुण्डविनायकः प्रदक्षिणनमस्कारैर्दिव्यैस्तन्नामसङ्ख्यया कर्तव्या नियतं शुद्धैर्मौनव्रतपरायणः ततः सन्तर्प्य विधिच्छैवान् ब्राह्मणान् सम्भवान् पुनरभ्यर्च्य विघ्नेशम् इमं मन्त्रमुदीरयेत् वक्रतुण्डसुराराध्य सूर्यकोटिसमप्रभ निर्विघ्नेनैव सततं काशीवासं प्रयच्छ मे इति सम्प्रार्थ्य विधिवत् पूजां कृत्वा पुनर्मुदा नमस्कृत्वा प्रसाद्यैनं गच्छेद्धुण्डिविनायकं ढुण्डिराजार्चनं सम्यक् कर्तव्यं विधिपूर्वकं तत्रैवार्चाविशेषेण पूजां कृत्वा ततः परं श्रीगणपति देवार्पणमस्तु। ॐ विघ्नेशो विश्ववरदो विश्वचक्षुर्जगत्पतिः हिरण्यरूपः सर्वात्मा ज्ञानरूपो जगन्मयः सर्वज्ञः सर्वगः शान्तो गजास्यो विगतज्वरः विश्वमूर्तिरमेयात्मा विश्वाधारः सनातनः सामगानप्रियो मन्त्री सत्त्वाधारः सुराधिपः समस्तसाक्षी निर्द्वन्द्वो निर्लिप्तो मोघविक्रमः नियतो निर्मलः पुण्य कामदः कान्तिदः कविः कामरूपी कामवेशो कमलाक्षः कलाधरः सुमुखः सर्वदः शुद्धो मूषिकाधिपवाहनः दीर्घतुण्डघनुः श्रीमान् अनन्तो मोहवर्जितः वक्रतुण्डः शूर्पकर्णो परमं पावनेश्वरः योगीशो योगवन्द्याङ्घ्रि रुमाजनुर्यापहः एकदन्तो महाग्रीवः शरण्यः सिद्धसेवितः सिद्धिदः करुणासिन्धुः भगवान् भव्यविग्रहः विकटः कपिलो ढुण्डी रुग्रो भीमोदरः शुभः गणाध्यक्षो गणाराध्यो गणेशो गणनायकः ज्योतिः स्वरूपो भूतात्मा धूमकेतुरनाकुलः कुमारगुरुरानन्दो हेरम्बो वेदसंस्तुतः नागोपवीति दुर्धर्षो बालदूर्वाङ्कुरप्रियः भालचन्द्रो विश्वधामा शिवपुत्रो विनायकः लीलावलम्बितवपुः पूर्णः परमसुन्दरः विघ्नान्धकारमार्तण्डो विघ्नारण्यदवानलः सिन्धूरवदनो नित्यो प्रभुः प्रथमपूजितः शरण्यदिव्यपादाब्जो भक्तमन्दारभूरुहः रत्नसिंहासनासीनो मणिकुण्डलमण्डितः भक्तकल्याणदोमेयः कल्याणगुणसंश्रयः एतानि दिव्यनामानि गणेशस्य महात्मनः पठनीयानि यत्नेन सर्वथा सर्वदेहिभिः नाम्नामेकैकमेतेषां सर्वसिद्धिप्रदायकं सर्वविघ्नेशनाम्नां तु फलं वक्तुं न शक्यते एकैकमेव तन्नाम दिव्यं जप्त्वा मुनीश्वराः प्रत्यूहमात्ररहितास्तिष्ठन्ति शिवपूजकाः
दूर्वायुग्मानि सङ्गृह्य नूतनान्यतियत्नतः पूजनीयो गणाध्यक्षो नाम्नामेकैकसङ्ख्यया नभस्य शुक्लपक्षस्य चतुर्थ्यां विधिपूर्वकं वक्रतुण्डे शकुण्डे तु स्नानं कृत्वा प्रयत्नतः वक्रतुण्डे समाराध्य सर्वाभीष्टप्रदायकं ध्यायेद् अघहरं शुद्ध काञ्चनाभमनामयम् ततः पूजां यथाशास्त्रं कृत्वा दूर्वाङ्कुरैर्नवः पूजाकार्याविशेषेण नामोच्चारणपूर्वकं ततश्च मोदकै दिव्यैः सुगन्धिघृतपाचितैः नैवेद्यं कल्पयेद्दिव्यं गणेशाय शुभावहम् अन्यैश्च परमानाद्यैर्भक्ष्यैर्भोज्यैर्मनोहरैः तोषणीयः प्रयत्नेन वक्रतुण्डविनायकः प्रदक्षिणनमस्कारैर्दिव्यैस्तन्नामसङ्ख्यया कर्तव्या नियतं शुद्धैर्मौनव्रतपरायणः ततः सन्तर्प्य विधिच्छैवान् ब्राह्मणान् सम्भवान् पुनरभ्यर्च्य विघ्नेशम् इमं मन्त्रमुदीरयेत् वक्रतुण्डसुराराध्य सूर्यकोटिसमप्रभ निर्विघ्नेनैव सततं काशीवासं प्रयच्छ मे इति सम्प्रार्थ्य विधिवत् पूजां कृत्वा पुनर्मुदा नमस्कृत्वा प्रसाद्यैनं गच्छेद्धुण्डिविनायकं ढुण्डिराजार्चनं सम्यक् कर्तव्यं विधिपूर्वकं तत्रैवार्चाविशेषेण पूजां कृत्वा ततः परं श्रीगणपतिदेवार्पणमस्तु। ॐ विघ्नेशो विश्ववरदो विश्वचक्षुर्जगत्पतिः हिरण्यरूपः सर्वात्मा ज्ञानरूपो जगन्मयः सर्वज्ञः सर्वगः शान्तो गजास्यो विगतज्वरः विश्वमूर्तिरमेयात्मा विश्वाधारः सनातनः सामगानप्रियो मन्त्री सत्त्वाधारः सुराधिपः समस्तसाक्षी निर्द्वन्द्वो निर्लिप्तो मोघविक्रमः नियतो निर्मलः पुण्य कामदः कान्तिदः कविः कामरूपी कामवेशो कमलाक्षः कलाधरः सुमुखः सर्वदः शुद्धो मूषिकाधिपवाहनः दीर्घतुण्डघनुः श्रीमान् अनन्तो मोहवर्जितः वक्रतुण्डः शूर्पकर्णो परमं पावनेश्वरः योगीशो योगवन्द्याङ्घ्रि रुमाजनुर्यापहः एकदन्तो महाग्रीवः शरण्यः सिद्धसेवितः सिद्धिदः करुणासिन्धुः भगवान् भव्यविग्रहः विकटः कपिलो ढुण्डी रुग्रो भीमोदरः शुभः गणाध्यक्षो गणाराध्यो गणेशो गणनायकः ज्योतिः स्वरूपो भूतात्मा धूमकेतुरनाकुलः कुमारगुरुरानन्दो हेरम्बो वेदसंस्तुतः नागोपवीति दुर्धर्षो बालदूर्वाङ्कुरप्रियः भालचन्द्रो विश्वधामा शिवपुत्रो विनायकः लीलावलम्बितवपुः पूर्णः परमसुन्दरः विघ्नान्धकारमार्तण्डो विघ्नारण्यदवानलः सिन्धूरवदनो नित्यो प्रभुः प्रथमपूजितः शरण्यदिव्यपादाब्जो भक्तमन्दारभूरुहः रत्नसिंहासनासीनो मणिकुण्डलमण्डितः भक्तकल्याणदोमेयः कल्याणगुणसंश्रयः एतानि दिव्यनामानि गणेशस्य महात्मनः पठनीयानि यत्नेन सर्वथा सर्वदेहिभिः नाम्नामेकैकमेतेषां सर्वसिद्धिप्रदायकं सर्वविघ्नेशनाम्नां तु फलं वक्तुं न शक्यते एकैकमेव तन्नाम
दिव्यं जप्त्वा मुनीश्वराः प्रत्यूहमात्ररहितास्तिष्ठन्ति शिवपूजकाः दूर्वायुग्मानि सङ्गृह्य नूतनान्यतियत्नतः पूजनीयो गणाध्यक्षो नाम्नामेकैकसङ्ख्यया नभस्य शुक्लपक्षस्य चतुर्थ्यां विधिपूर्वकं वक्रतुण्डे शकुण्डे तु स्नानं कृत्वा प्रयत्नतः वक्रतुण्डे समाराध्य सर्वाभीष्टप्रदायकं ध्यायेद् अघहरं शुद्ध काञ्चनाभमनामयम् ततः पूजां यथाशास्त्रं कृत्वा दूर्वाङ्कुरैर्नवः पूजाकार्याविशेषेण नामोच्चारणपूर्वकं ततश्च मोदकै दिव्यैः सुगन्धिघृतपाचितैः नैवेद्यं कल्पयेद्दिव्यं गणेशाय शुभावहम् अन्यैश्च परमानाद्यैर्भक्ष्यैर्भोज्यैर्मनोहरैः तोषणीयः प्रयत्नेन वक्रतुण्डविनायकः प्रदक्षिणनमस्कारैर्दिव्यैस्तन्नामसङ्ख्यया कर्तव्या नियतं शुद्धैर्मौनव्रतपरायणः ततः सन्तर्प्य विधिच्छैवान् ब्राह्मणान् सम्भवान् पुनरभ्यर्च्य विघ्नेशम् इमं मन्त्रमुदीरयेत् वक्रतुण्डसुराराध्य सूर्यकोटिसमप्रभ निर्विघ्नेनैव सततं काशीवासं प्रयच्छ मे इति सम्प्रार्थ्य विधिवत् पूजां कृत्वा पुनर्मुदा नमस्कृत्वा प्रसाद्यैनं गच्छेद्धुण्डिविनायकं ढुण्डिराजार्चनं सम्यक् कर्तव्यं विधिपूर्वकं तत्रैवार्चाविशेषेण पूजां कृत्वा ततः परं श्रीगणपति देवार्पणमस्तु। ॐ विघ्नेशो विश्ववरदो विश्वचक्षुर्जगत्पतिः हिरण्यरूपः सर्वात्मा ज्ञानरूपो जगन्मयः सर्वज्ञः सर्वगः शान्तो गजास्यो विगतज्वरः विश्वमूर्तिरमेयात्मा विश्वाधारः सनातनः सामगानप्रियो मन्त्री सत्त्वाधारः सुराधिपः समस्तसाक्षी निर्द्वन्द्वो निर्लिप्तो मोघविक्रमः नियतो निर्मलः पुण्य कामदः कान्तिदः कविः कामरूपी कामवेशो कमलाक्षः कलाधरः सुमुखः सर्वदः शुद्धो मूषिकाधिपवाहनः दीर्घतुण्डघनुः श्रीमान् अनन्तो मोहवर्जितः वक्रतुण्डः शूर्पकर्णो परमं पावनेश्वरः योगीशो योगवन्द्याङ्घ्रि रुमाजनुर्यापहः एकदन्तो महाग्रीवः शरण्यः सिद्धसेवितः सिद्धिदः करुणासिन्धुः भगवान् भव्यविग्रहः विकटः कपिलो ढुण्डी रुग्रो भीमोदरः शुभः गणाध्यक्षो गणाराध्यो गणेशो गणनायकः ज्योतिः स्वरूपो भूतात्मा धूमकेतुरनाकुलः कुमारगुरुरानन्दो हेरम्बो वेदसंस्तुतः नागोपवीति दुर्धर्षो बालदूर्वाङ्कुरप्रियः भालचन्द्रो विश्वधामा शिवपुत्रो विनायकः लीलावलम्बितवपुः पूर्णः परमसुन्दरः विघ्नान्धकारमार्तण्डो विघ्नारण्यदवानलः सिन्धूरवदनो नित्यो प्रभुः प्रथमपूजितः शरण्यदिव्यपादाब्जो भक्तमन्दारभूरुहः रत्नसिंहासनासीनो मणिकुण्डलमण्डितः भक्तकल्याणदोमेयः कल्याणगुणसंश्रयः एतानि दिव्यनामानि गणेशस्य महात्मनः पठनीयानि यत्नेन सर्वथा सर्वदेहिभिः नाम्नामेकैकमेतेषां सर्वसिद्धिप्रदायकं
सर्वविघ्नेशनाम्नां तु फलं वक्तुं न शक्यते। एकैकमेव तन्नाम दिव्यं जप्त्वा मुनीश्वराः प्रत्यूहमात्ररहितास्तिष्ठन्ति शिवपूजकाः। दूर्वायुग्मानि सङ्गृह्य नूतनान्यति यत्नतः पूजनीयो गणाध्यक्षो नाम्नामेकैकसङ्ख्यया। नभस्य शुक्लपक्षस्य चतुर्थ्यां विधिपूर्वकं वक्रतुण्डे शकुण्डे तु स्नानं कृत्वा प्रयत्नतः वक्रतुण्डे समाराध्य सर्वाभीष्टप्रदायकं ध्यायेद् अघहरं शुद्ध काञ्चनाभमनामयं। ततः पूजां यथाशास्त्रं कृत्वा दूर्वाङ्कुरैर्नवः पूजाकार्याविशेषेण नामोच्चारणपूर्वकं ततश्च मोदकै दिव्यैः सुगन्धिघृतपाचितैः नैवेद्यं कल्पयेद्दिव्यं गणेशाय शुभावहम्। अन्यैश्च परमानाद्यैर्भक्ष्यैर्भोज्यैर्मनोहरैः तोषणीयः प्रयत्नेन वक्रतुण्डविनायकः प्रदक्षिणनमस्कारैर्दिव्यैस्तन्नामसङ्ख्यया कर्तव्या नियतं शुद्धैर्मौनव्रतपरायणः। ततः सन्तर्प्य विधिच्छैवान् ब्राह्मणान् सम्भवान् पुनरभ्यर्च्य विघ्नेशम् इमं मन्त्रमुदीरयेत्। वक्रतुण्डसुराराध्य सूर्यकोटिसमप्रभ निर्विघ्नेनैव सततं काशीवासं प्रयच्छ मे इति सम्प्रार्थ्य विधिवत् पूजां कृत्वा पुनर्मुदा नमस्कृत्वा प्रसाद्यैनं गच्छेद्धुण्डिविनायकं। ढुण्डिराजार्चनं सम्यक् कर्तव्यं विधिपूर्वकं तत्रैवार्चाविशेषेण पूजां कृत्वा ततः परं श्रीगणपतिदेवार्पणमस्तु। ॐ विघ्नेशो विश्ववरदो विश्वचक्षुर्जगत्पतिः हिरण्यरूपः सर्वात्मा ज्ञानरूपो जगन्मयः सर्वज्ञः सर्वगः शान्तो गजास्यो विगतज्वरः विश्वमूर्तिरमेयात्मा विश्वाधारः सनातनः सामगानप्रियो मन्त्री सत्त्वाधारः सुराधिपः समस्तसाक्षी निर्द्वन्द्वो निर्लिप्तो मोघविक्रमः नियतो निर्मलः पुण्य कामदः कान्तिदः कविः कामरूपी कामवेशो कमलाक्षः कलाधरः सुमुखः सर्वदः शुद्धो मूषिकाधिपवाहनः दीर्घतुण्डघनुः श्रीमान् अनन्तो मोहवर्जितः वक्रतुण्डः शूर्पकर्णो परमं पावनेश्वरः योगीशो योगवन्द्याङ्घ्रि रुमाजनुर्यापहः एकदन्तो महाग्रीवः शरण्यः सिद्धसेवितः सिद्धिदः करुणासिन्धुः भगवान् भव्यविग्रहः विकटः कपिलो ढुण्डी रुग्रो भीमोदरः शुभः गणाध्यक्षो गणाराध्यो गणेशो गणनायकः ज्योतिः स्वरूपो भूतात्मा धूमकेतुरनाकुलः कुमारगुरुरानन्दो हेरम्बो वेदसंस्तुतः नागोपवीति दुर्धर्षो बालदूर्वाङ्कुरप्रियः भालचन्द्रो विश्वधामा शिवपुत्रो विनायकः लीलावलम्बितवपुः पूर्णः परमसुन्दरः विघ्नान्धकारमार्तण्डो विघ्नारण्यदवानलः सिन्धूरवदनो नित्यो प्रभुः प्रथमपूजितः शरण्यदिव्यपादाब्जो भक्तमन्दारभूरुहः रत्नसिंहासनासीनो मणिकुण्डलमण्डितः भक्तकल्याणदोमेयः कल्याणगुणसंश्रयः एतानि दिव्यनामानि गणेशस्य महात्मनः पठनीयानि यत्नेन
सर्वथा सर्वदेहिभिः नाम्नामेकैकमेतेषां सर्वसिद्धिप्रदायकं सर्वविघ्नेशनाम्नां तु फलं वक्तुं न शक्यते। एकैकमेव तन्नाम दिव्यं जप्त्वा मुनीश्वराः प्रत्यूहमात्ररहितास्तिष्ठन्ति शिवपूजकाः। दूर्वायुग्मानि सङ्गृह्य नूतनान्यति यत्नतः पूजनीयो गणाध्यक्षो नाम्नामेकैकसङ्ख्यया नभस्य शुक्लपक्षस्य चतुर्थ्यां विधिपूर्वकं वक्रतुण्डे शकुण्डे तु स्नानं कृत्वा प्रयत्नतः वक्रतुण्डे समाराध्य सर्वाभीष्टप्रदायकं ध्यायेद् अघहरं शुद्ध काञ्चनाभमनामयम्। ततः पूजां यथाशास्त्रं कृत्वा दूर्वाङ्कुरैर्नवः पूजाकार्याविशेषेण नामोच्चारणपूर्वकं ततश्च मोदकै दिव्यैः सुगन्धिघृतपाचितैः नैवेद्यं कल्पयेद्दिव्यं गणेशाय शुभावहम्। अन्यैश्च परमानाद्यैर्भक्ष्यैर्भोज्यैर्मनोहरैः तोषणीयः प्रयत्नेन वक्रतुण्डविनायकः प्रदक्षिणनमस्कारैर्दिव्यैस्तन्नामसङ्ख्यया कर्तव्या नियतं शुद्धैर्मौनव्रतपरायणः। ततः सन्तर्प्य विधिच्छैवान् ब्राह्मणान् सम्भवान् पुनरभ्यर्च्य विघ्नेशम् इमं मन्त्रमुदीरयेत्। वक्रतुण्डसुराराध्य सूर्यकोटिसमप्रभ निर्विघ्नेनैव सततं काशीवासं प्रयच्छ मे इति सम्प्रार्थ्य विधिवत् पूजां कृत्वा पुनर्मुदा नमस्कृत्वा प्रसाद्यैनं गच्छेद्धुण्डिविनायकं। ढुण्डिराजार्चनं सम्यक् कर्तव्यं विधिपूर्वकं तत्रैवार्चाविशेषेण पूजां कृत्वा ततः परं श्रीगणपतिदेवार्पणमस्तु। ॐ विघ्नेशो विश्ववरदो विश्वचक्षुर्जगत्पतिः हिरण्यरूपः सर्वात्मा ज्ञानरूपो जगन्मयः सर्वज्ञः सर्वगः शान्तो गजास्यो विगतज्वरः विश्वमूर्तिरमेयात्मा विश्वाधारः सनातनः सामगानप्रियो मन्त्री सत्त्वाधारः सुराधिपः समस्तसाक्षी निर्द्वन्द्वो निर्लिप्तो मोघविक्रमः नियतो निर्मलः पुण्य कामदः कान्तिदः कविः कामरूपी कामवेशो कमलाक्षः कलाधरः सुमुखः सर्वदः शुद्धो मूषिकाधिपवाहनः दीर्घतुण्डघनुः श्रीमान् अनन्तो मोहवर्जितः वक्रतुण्डः शूर्पकर्णो परमं पावनेश्वरः योगीशो योगवन्द्याङ्घ्रि रुमाजनुर्यापहः एकदन्तो महाग्रीवः शरण्यः सिद्धसेवितः सिद्धिदः करुणासिन्धुः भगवान् भव्यविग्रहः विकटः कपिलो ढुण्डी रुग्रो भीमोदरः शुभः गणाध्यक्षो गणाराध्यो गणेशो गणनायकः ज्योतिः स्वरूपो भूतात्मा धूमकेतुरनाकुलः कुमारगुरुरानन्दो हेरम्बो वेदसंस्तुतः नागोपवीति दुर्धर्षो बालदूर्वाङ्कुरप्रियः भालचन्द्रो विश्वधामा शिवपुत्रो विनायकः लीलावलम्बितवपुः पूर्णः परमसुन्दरः विघ्नान्धकारमार्तण्डो विघ्नारण्यदवानलः सिन्धूरवदनो नित्यो प्रभुः प्रथमपूजितः शरण्यदिव्यपादाब्जो भक्तमन्दारभूरुहः रत्नसिंहासनासीनो मणिकुण्डलमण्डितः भक्तकल्याणदोमेयः कल्याणगुणसंश्रयः
एतानि दिव्यनामानि गणेशस्य महात्मनः पठनीयानि यत्नेन सर्वथा सर्वदेहिभिः नाम्नामेकैकमेतेषां सर्वसिद्धिप्रदायकं सर्वविघ्नेशनाम्नां तु फलं वक्तुं न शक्यते एकैकमेव तन्नाम दिव्यं जप्त्वा मुनीश्वराः प्रत्यूहमात्ररहितास्तिष्ठन्ति शिवपूजकाः दूर्वायुग्मानि सङ्गृह्य नूतनान्यतियत्नतः पूजनीयो गणाध्यक्षो नाम्नामेकैकसङ्ख्यया नभस्य शुक्लपक्षस्य चतुर्थ्यां विधिपूर्वकं वक्रतुण्डे शकुण्डे तु स्नानं कृत्वा प्रयत्नतः वक्रतुण्डे समाराध्य सर्वाभीष्टप्रदायकं ध्यायेद् अघहरं शुद्ध काञ्चनाभमनामयम् ततः पूजां यथाशास्त्रं कृत्वा दूर्वाङ्कुरैर्नवः पूजाकार्याविशेषेण नामोच्चारणपूर्वकं ततश्च मोदकै दिव्यैः सुगन्धिघृतपाचितैः नैवेद्यं कल्पयेद्दिव्यं गणेशाय शुभावहम् अन्यैश्च परमानाद्यैर्भक्ष्यैर्भोज्यैर्मनोहरैः तोषणीयः प्रयत्नेन वक्रतुण्डविनायकः प्रदक्षिणनमस्कारैर्दिव्यैस्तन्नामसङ्ख्यया कर्तव्या नियतं शुद्धैर्मौनव्रतपरायणः ततः सन्तर्प्य विधिच्छैवान् ब्राह्मणान् सम्भवान् पुनरभ्यर्च्य विघ्नेशम् इमं मन्त्रमुदीरयेत् वक्रतुण्डसुराराध्य सूर्यकोटिसमप्रभ निर्विघ्नेनैव सततं काशीवासं प्रयच्छ मे इति सम्प्रार्थ्य विधिवत् पूजां कृत्वा पुनर्मुदा नमस्कृत्वा प्रसाद्यैनं गच्छेद्धुण्डिविनायकं ढुण्डिराजार्चनं सम्यक् कर्तव्यं विधिपूर्वकं तत्रैवार्चाविशेषेण पूजां कृत्वा ततः परं श्रीगणपतिदेवार्पणमस्तु।